ओम अस्य श्री हनुमद्बडबाल स्तोत्र महामंत्रस्य श्रीरामचंद्र ऋषिः श्री बडबाल हनुमान देवता समस्त रोग प्रशमनार्थम आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम समस्त पापक्षयार्थम श्री सीतारामचंद्र प्रीत्यर्थम हनुमद्बडबाल स्तोत्र जपमहं करिष्ये। ओम ह्रां ह्रीं ओम नमो भगवते श्री महाहनुमते प्रकट पराक्रम सकल दिङ्मण्डल यशोवितान धवळीकृत जगत्त्रितया वज्रदेहा रुद्रावतारा लंकापुरी दहन उमानलमन्त्र उदधि बन्धन दशशिरः कृतान्तक सीताश्वासन वायुपुत्र अंजनी गर्भ संभूता श्रीराम लक्ष्मणानन्दकरा कपिसैन्य प्राकार सुग्रीव साहाय्य करण पर्वतोत्पाटन कुमार ब्रह्मचारिन् गंभीर नाद सर्व पापग्रह वारण सर्वज्वरोच्चाटन डाकिनी विध्वंसन। ओम ह्रां ह्रीं ओम नमो भगवते महावीराय सर्वदुःख निवारणाय ग्रहमंडल भूतमंडल सर्व पिशाच मंडलोच्चाटन भूतज्वरैकाहिकज्वर द्वाहिकज्वर त्राहिकज्वर चातुर्धिकज्वर संतापज्वर विषमज्वर तापज्वर महेश्वर वैष्णवज्वरान् छिन्दि छिन्दि यक्ष राक्षस भूत प्रेत पिशाचान् उच्चाटय उच्चाटय। ओम ह्रां श्रीं ओम नमो भगवते श्री महाहनुमते। ओम ह्रां ह्रीं ह्रूं ह्राः आं हां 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 औं सौं येहि येहि। ओम हं ओम हं ओम हं। ओम नमो भगवते श्री महाहनुमते श्रवण चक्षुर्भूतानां शाकिनी ढाकिनी विषमदुष्टानां सर्वविषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकल मायां भेदय भेदय। ओम ह्रां ह्रीं ओम नमो भगवते श्री महाहनुमते सर्वग्रहोच्चाटन परबलं क्षोभय क्षोभय सकल बंधन मोक्षणं कुरु कुरु शिरशूल गुल्फशूल सर्वशूल निर्मूलय निर्मूलय नागपाश अनंत वासुकि तक्षक कर्कोटक कालीयान् यक्षकुल जलगत बिलगत रात्रिंचर दिवाचर सर्वान् निर्विशं कुरु कुरु स्वाहा। राजभय चोरभय परयंत्र परमंत्र परतंत्र परविद्या छेदय छेदय स्वमंत्र स्वयंत्र स्वविद्य प्रकटय प्रकटय सर्वारिष्ठान् नाशय नाशय सर्वशत्रून् नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा।